विष्णुनामाष्टकस्तोत्रं श्रीवामनपुराणे श्रीगणेशाय नमः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति, शत्रुसैन्यं क्षयं याति, दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे, ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। इति श्रीवामनपुराणे विष्णुनामाष्टकस्तोत्रं सम्पूर्णम्। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति, शत्रुसैन्यं क्षयं याति, दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे, ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति, शत्रुसैन्यं क्षयं याति, दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे, ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति, शत्रुसैन्यं क्षयं याति, दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे, ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति, शत्रुसैन्यं क्षयं याति, दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे, ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति, शत्रुसैन्यं क्षयं याति, दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे, ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति, शत्रुसैन्यं क्षयं याति, दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे, ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति, शत्रुसैन्यं क्षयं याति, दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे, ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं। दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं पठेत्। त्रिसन्ध्यं यः पठेन्नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैवमेतन्नामाष्टकं। पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुखदो भवेत्। गङ्गाया मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठे नरः। वीडियो को लाइक करें, चैनल को सब्सक्राइब करें और ज़्यादा से ज़्यादा शेयर करें। जय श्री गणेश।